Namaste devotees. Today it is the auspicious day of Papamochani Ekadashi. So I am chanting a two-line mantra from Sri Vishnu Sahasranama Stotra today. By listening to this stotra today with devotion for 108 times each in the morning and evening, sins done in previous and this birth will be removed, mental stress will be removed, and happiness will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Vishnu Devaya Namaha. भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु। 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 भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता। विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता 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 विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता। विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता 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 विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता। विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता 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 विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता। विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता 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 विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता। विश्वयोनिः पुनर्वसु भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु।